नमस्कारः, स्वागतमत्र भवताम् अस्मिन् संस्कृतवार्ताप्रसारणे। अहमस्मि यशि भारद्वाज। सम्प्रति अद्यतनवार्ताः। 2G टेलिकॉम इत्यस्य 22,000 अधिकारपत्राणां निरस्तीकरणस्य आदेशे राष्ट्रपतेः परामर्शं प्राप्तुं प्रशासनं सहमतं जातम्। दूरसञ्चारमन्त्रिणा कपिलसिब्बलेन ज्ञापितं यदयं प्रस्तावः विगतदिवसे मन्त्रिमण्डलीय सम्मेलने स्वीकृतः। सर्वोच्च न्यायालयस्य अस्य आदेशस्य प्रभावः तादृशेषु अन्यक्षेत्रेषु अपि प्रभावं जनयितुं शक्नोति येषु प्रथमागमनम् आधृत्य प्राप्तेरधिकारस्य नियमः अनुपाल्यते इति कथयता दूरसञ्चारमन्त्रालयेन राष्ट्रपतेः परामर्शः समाकारितः आसीत्। निर्वाचनायोगेन झारखण्डराज्यात् राज्यसभायाः स्थानद्वयस्य कृते नूतननिर्वाचनार्थम् आगामि मासे 3 दिनाङ्को निर्धारितः। धनबलप्रयोगस्य विधायकानां क्रयविक्रयस्य च वृत्तानि अनुसृत्य एताभ्यां स्थानाभ्यां निर्वाचनं मतदानदिने एव तत्कालं निरस्तीकृतम् आसीत्। नूतनकार्यक्रमानुसारम् अधिसूचनायाः प्रसारणम् आगामि सोमवासरे भविता। ततः परम् अग्रिमं सोमवासरं यावत् नामाङ्कनपत्राणां पञ्जीकरणं शक्ष्यते। नामाङ्कनपत्राणां सूक्ष्मेक्षणं मंगलवासरे भविता। ततः परं बृहस्पतिवासरं यावत् नामाङ्कनपत्राणां प्रत्यावर्तनं शक्ष्यते। अहमदाबादे एकेन न्यायालयेन कथितं यत् सर्वोच्च न्यायालयेन नियुक्तेन विशेष अन्वीक्षण दलेन 10 वर्षपूर्वं गुजरात उपद्रवेषु जाकिया जाफरी इत्यनया पञ्जीकारिते उपालम्भे नरेन्द्र मोदीम् इतरान् 57 जनान् च विरुध्य किमपि साक्ष्यं नैव प्राप्तम्। न्यायालयेन इदमप्यादिष्टम् यत् गुलबर्ग सोसायटी इति स्थले सञ्जातोपद्रवेण संयुक्तानि सर्वाणि प्रपत्राणि जाकियायै प्रदेयानि। जाकिया जाफरी इत्यस्याः भर्ता कांग्रेस सांसदः एहसास जाफरी एतेषु उपद्रवेषु एव हतोऽभूत्। सीरियादेशे होम्स समेतेषु नैकेषु नगरेषु सेनाभिर्विहित गोलिकाप्रहारैः न्यूनान्न्यूनं 66 जनाः व्यापादिताः इति सूच्यते। विगतदिवसे देशे युद्धविरामस्य कृते निर्धारितावधे प्राक् सीरिया प्रशासनेन प्रशासनविरोध्यान्दोलनकारिभ्यः अस्त्रत्यागस्य लिखितप्रतिज्ञातं समाकारितम् आसीत्। विद्रोहिभ्यः धनस्य उपलब्धिः नैव कारयिष्यते इत्याश्वासनमपि प्रशासनेन अध्यर्थितम् आसीत्। संयुक्तराष्ट्रसङ्घे अमेरिकायाः दूतेन सुशान राइसेन कथितं यत् सीरिया प्रशासने अपीडकृतेः कालः समायातः। अत्रान्तरे सीरिया विषयान् आधृत्य संयुक्तराष्ट्रसङ्घस्य विशेषदूतः कोफी अन्नानः सीरियादेशे अपीडवृद्ध्यर्थम् ईरानदेशस्य समर्थनम् अधिगन्तुं तेहरान नगरं सम्प्राप्तः। इतः प्राक् तुर्कीदेशे वार्ताहरैः सह भाषमाणेन कोफी अन्नानेन कथितं यत् यद्यपि सततं हिंसाप्रवर्तनं चिन्ताकरं वर्तते तथापि बृहस्पतिवासरं यावत् शान्तियोजनायाः पालनम् आलक्ष्य असौ अधुनापि आशान्वितोऽस्ति। चीनदेशस्य शासि कम्युनिस्ट दलेन स्वीयः एकः वरिष्ठः राजनीतिज्ञः अनुशासनहीनतायाः आरोपे दलात् निष्कासितः। सममेव च तस्य पत्नी अपि एकस्य ब्रिटेनदेशस्य व्यवसायिनः हत्यारोपे आरोपिता अस्ति। चीनदेशस्य प्राशासनिक वार्तातन्त्रानुसारं बो शिलाई इत्यस्मिन् गम्भीर अनुशासनविहीन गतिविधिषु संलिप्तेः आरोपाः सन्ति। अतः असौ दलस्य 25 सदस्यात्मक शासि परिषदः निष्कासितः। अमेरिकीय राष्ट्रपतिपदस्य भावि निर्वाचनेषु नामाङ्कन प्रक्रियायां रिपब्लिकन दलस्य प्रत्याशिना रिक सेंटोरम इत्यनेन स्वीय नाम प्रत्यावर्तनं घोषितम्। तस्य अनेन निर्णयेन राष्ट्रपतिपदस्य प्रबल प्रत्याशिना मिट रोमनी इत्यस्य राष्ट्रपतिपदाय निर्वाचनमार्गः प्रशस्तः जातः। अधुना रोमनी इत्यस्य प्रतिस्पर्धा बराक ओबामा इत्यनेन सहैव भविता। ओलम्पिक क्रीडाभ्यः योग्यतापादकद्वन्द्वेषु कजाकिस्तानदेशे अस्ताना नगरे अद्य चतुर्णां भारतीय मुष्टिकानाम् उपान्त्यचक्रीयद्वन्द्वाः भविष्यन्ति। 56 किलोग्राम भारवर्गे भारतस्य शिवा थापा इत्यस्य उपान्त्यस्पर्धा जापानदेशस्य सातोशी सिमिजुना सह भविष्यति। 61 किलोग्राम भारवर्गे उपान्त्यचक्रे सुमित सांगवानस्य द्वन्द्वः जॉर्डन देशस्य हियाब लमात जोल्टेन सह निर्धारितः। मनप्रीत सिंहस्य उपान्त्यद्वन्द्वः ईरानदेशस्य अली मजहरीं विरुध्य वर्तते। 91 किलोग्राम भारादधिकस्य वर्गे परमजीत समोटः अपि उपान्त्यचक्रं प्रविष्टः। ओलम्पिक स्पर्धाभ्यः तेन पश्चात् अन्तिमस्पर्धापि विजेतव्यः भविता। इंडियन प्रीमियर लीग स्पर्धासु अद्य 12 द्वन्द्वे विगतवर्षस्य उपविजेतुः मुम्बई इंडियन्स इति दलस्य समक्षं राजस्थान रॉयल्स दलं भविता।
यदि अङ्कतालिकायां मूर्ध्नि वर्तते मुम्बै इण्डियन्स् दलेन अधुनावधि क्रीडितेषु 3 द्वन्द्वेषु द्वन्द्वद्वये विजयो अधिगतः, एकस्मिंश्च द्वन्द्वे पराजयः। अनेन सहैव सम्पन्नतामाप्नोति संस्कृतवार्ता प्रसारणमेतत्। श्वः नूतनाः वार्ताः समुपादाय पुनरागमिष्यामः। शुभमस्तु।